ओम श्री परमात्मने नमः। यस्य स्मरणमात्रेण जन्म संसार बंधनात् विमुच्यते नमस्तस्यै विष्णवे प्रभविष्णवे। नमः समस्तभूतानामादिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे। वैशम्पायनुवाच श्रुत्वा धर्माणि शेषेण पावनानि च सर्वशः युधिष्ठिरः शान्तनवम् पुनरेवाभ्यभाषतः। युधिष्ठिरोवाच किमेकं देवतं लोके किं वाक्येन परायणं स्तुवन्तं कं कमर्चन्तं प्रायुर्नमनाशुभम्। को धर्मः सर्वधर्माणां भवतः परमो मतः किं जप्यन्मुच्येत जन्तु जन्म संसार बन्धनात्। भीष्मोवाच जगत्प्रभुं देवदेव मननन्तं पुरुषोत्तमं स्तवं नाम सहस्रेण पुरुषः तथत्योत्थितः। त्वमेव चारयन्नित्यं भक्त्या पुरुषमव्ययम् ध्यायन् स्तवन्नमतश्चैव यजमानस्तमेव च। अनादिनिधनं विष्णुं सर्वलोके महेश्वरम् लोकाध्यक्षं त्वन्नित्यं सर्वदुःखातिगो भवेत्। ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतो भवोद्भवम्। एषं मे सर्वधर्माणां धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरीकाक्ष स्तवेरन्नरः सदः। परमं यो महत्तेजः परमं यो महत्तपः परमं यो महद्ब्रह्मा परमं यः परायणं पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलम् देवतं देवतानां च भूतानां यो व्ययः पितः यतः सर्वाणि भूतानि भवन्त्यादियुगागमे। यस्मिंश्च प्रलयं यान्ति पुनरेव युगक्षये तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रं मे शृणं पापभयाप्यहम्। यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये। ॐ विश्वं विष्णोटत्कारो भूतभव्यभवत्प्रभुः भूतकृतभूतभृतभावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमा गतिः। अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदां नेता प्रधानपुरुषेश्वरः। नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः सर्वः सर्वः शिवः साणुर्भूतार्धिनिरव्ययः सम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः स्वयंभू शम्भुरादित्य पुष्पराक्षो महास्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो श्रीकेशो पद्मनाभोऽमरप्रभुः विश्वकर्मा मनुत्तष्टा स्तविष्टास्ति वीरो ध्रुवः
आग्रह शाश्वतः कृष्णो लोहिताक्षः प्रतर्दनः प्रभूतिस्त्रिकुबुधामं पवित्रं मङ्गलं परम् ईशानः प्राणदः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रमः अनुत्तमो दुरादर्शः कृतज्ञः कृतिरात्मवान् सुरेशः शरणः शर्मा विश्वरेता प्रजाभवः अह संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्ध सिद्धि सर्वादुरुच्यतः वृखाकपरिमेयात्मा सर्वयोगविनिः स्मृतः वसुरसुमनः सत्यः सम्मात्मा संमितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरः बभ्रुर्विश्वयोनिशुचिस्रवाः अमृतः शाश्वतः स्थाणुर्वरारोहो महातपः सर्वगः सर्वशुद्धानो वृक्षसेनो जनार्दनः वेदो वेदविदाङ्गो वेदाङ्गो वेदविदकविः लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्व्यूह चतुर्दुष्टः चतुर्भुजः भ्राजृणभोजनं भोक्ता सह जिष्णु गदादिजः अनघो विजयो जेता विश्वयोनि पुनर्वसुः उपेन्द्रो वामनः प्रांशुर्मोघः शुचिर्जितः अतीन्द्रियः संग्रहो सर्गो धर्मात्मा नियमो यमः वेद्यो वेद्य सदा योगी वीरः मदवो मधु अतीन्द्रो महामायो महोत्सोहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाधृति अनिर्दिश्ये वपुः श्रीमान् मे आत्मा महाधिकृत् महेश्वासो महीभर्ता श्रीनिवासः सतां गतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविदाम्पतिः मरीचिर्दमनो हंसः सुपर्णो भुजगोत्तमः हिरण्यनाभः सुतपा पद्मनाभः प्रजापतिः अमृत्यः सर्वदिक्सिंहः सन्धाता सन्धिमान् स्थिरः अजो दुर्मणसः स्वात्ता विश्वरात्मा सुरारिः गुरुगुरुत्तमो धामः सत्यः सत्यपराक्रमः निमिखो निमिखः वाग्भिः वाचस्पतिरुदारणिः अग्रणीमाग्रणी श्रीमान् नान्यो नेता समीरणा सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात् अवावर्तोन्वृत्तात्मा संव्रतः सममर्दनः अंहः संवत्सरो वरहि नीलो धरणीधर सुप्रसादः प्रसन्नात्मा विश्वधग् विश्वभुक्भुभु सत्कृतः सत्कृतः साधुर्जिष्णो नारायणो नरः असंख्येयो प्रयेयात्मा विशिष्टः सृष्टिकिच्छिषिः सिद्ध्यर्थः सिद्धसङ्कल्पः सिद्धिरः सिद्धिसाधनः वृखा हि वृखहो विष्णो वृकपर्वा वृकोदरः वर्धनो वर्धमानश्च
विविक्तः श्रुतिसागरः सुभजो दुर्धरो वाग्मिः महेन्द्रो वसुदो वसुः नेकरूपो वहद्रूपम् शिपिवृष्टः ओजस्तेजो द्युतिधरः प्रकाशात्मा प्रतापनः हृद्यष्ट्वाक्षरो मन्त्रः चन्द्रशुभ्राकरद्युतिः अमृता सद्भवो भानुः शशिबिन्दुः सुरेशरः औखदं जगतः सेतुः सत्यधर्मपराक्रमः भूतभव्यभवन्नाथः पवनः पावनो नलः कामः कामकृतकान्तः कामः कामप्रदप्रभुः युगादिकृतयुगावर्तो नेकमायो महासनः अदृश्यो व्यक्तरूपश्च सहस्रजितनञ्जितः विशिष्टो विशिष्टशिष्टे से शिखण्डी नखो व्रखः क्रोधः क्रोधकृतकृता विष्णुमाही महीधरः अच्युतः प्रथितः प्राणः प्राणदो वासवानुजः अपानिधिर्निष्ठानः प्रमतः प्रतितिष्ठतः स्कन्दः स्कन्धरो धर्यो वरदो वायुवाहन वासुदेवो बृहद्भानो रादिदेव पुरन्दरः अशोकस्तारणस्तारः सूरः सौरिजनेश्वरः अनुकूलः सतावर्तः पद्मी पद्मनिभीक्षणः पद्मनाभो विरन्दाक्षः पद्यगर्भः शरीरभृत् महारुद्धो वृद्धात्मा महोक्षो गरुडध्वजः अतुलः सरवो भीमः समज्ञो हवीर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः विक्षरो रोहितो मार्गो हेतुर्दामोदरोहसः महीधरो महाभागो वेगवानमितासनः उद्भवः क्षोभणो देवः श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहा व्यवसायो व्यवस्थानः स्थानः स्थानदो ध्रुवः परिद्धिः परमतस्पुष्ट पुष्टः सुवेक्षणः रामो विरामो विर्जो मार्गो नेयो नयो नयः वीरः शक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रवणः प्रथुः हिरण्यगर्भशत्रुघ्नो व्याप्तो वायुरधोक्षज ऋतुः सुदर्शनः कालः परमेष्टि परिग्रह उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारः स्थावरस्ताणुः प्रमाणं बीजमव्ययम् अर्थोऽनर्थो महाकोशो महाभोगो महाधनः अनिर्विष्णुस्थितो विष्णु भूधर्मो यो महामखः नक्षत्रेम नक्षत्री क्षमा क्षमा समीहनः यज्ञ इज्यो महे यज्ञ क्रतु सत्रं सतां गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुरतः सुख सूक्षः सुघोषो सुखदा सुहत् मनोहरो जितक्रोधो वीरबाहुविदारणः स्वापनः स्वावपो व्यापी नेकात्मानेककर्मकृत् वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः धर्मगुभधर्मकद्धर्मी सदसत्तक्षमक्षरम्
अविज्ञाता सहस्रांशु विधाता कृतलक्षणः गवस्तनेमिषस्त्वं सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरो गोपितरगोप्ता ज्ञानगम्यपुरातनः शरीरभूतभृद्भोक्ता कपीन्द्रो भूरिदक्षिणः।